श्रीगणेशाय नमः अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषि अनुष्टुप्छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरुबीजम् दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे जपि विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणाम् यन्नः कस्य चिताख्यातम् ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्रसर्वभूतोपकारकम् देव्यास्तु कवचम् पुण्यम् तच्छृण्णुष्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति च नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गे चैव भयार्ता शरणं गताः न जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते ये त्वां स्मरन्ति देवीशी न संशयः प्रेतसंस्थातु वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्कमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीथं देवानां च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवी दुष्प्रेक्षी शत्रूणां भयवर्धिनी प्रार्थ्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेवतु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद्वायव्यां मृगवाहिनी उदीच्यां रक्षकौबेरीशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षे दधस्तात् वैष्णवी तथा एवं दश दिशो रक्षेचां दाशववाहनां जया मे अग्रतस्थातु विजयास्थातु पृष्ठतः हाजिता पार्श्वे तु दक्षिणे चापराजिता शिखामे द्योतिनी रक्षे तु मा बूढि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षे यश्वसिनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च सुगन्धा च उत्तरोष्टी च चर्चिका अधरी चामृतकला जिह्मायां च चा सरस्वती धनुर्धरी नीलग्रीवा बहिः कण्ठी नलिका नलकूबरी स्कन्धयो खड्गिनी रक्षेत् बाहुमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीस्तथा नखाचूलेश्वरी रक्षेत् भुक्षौ रक्षेन् नलेश्वरी स्तनौ रक्षेन् रक्षे महालक्ष्मी मनशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेद् गुह्यं गुह्येश्वरी तथा पूतना कामिकामेढ्रं गुदे महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जङ्घी महाबला प्रोक्ता सर्वकायिनी गुल्फयोसिंहि च चा पादौ चामित तेजसी पादाङ्गुलीः श्रीर्मे रक्षीत्पादाधस्तवासिनी नखाण्डं कराली च केषांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्व